अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता लोकानामुपकाराय तस्मै पाणिनये नमः। नमः सर्वेभ्यः। मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य अद्य परिभाषाप्रकरणस्य प्रश्नोत्तरीं प्रस्तौमि। आरभामहे। तत्र परिभाषाप्रकरणं सिद्धान्तकौमुद्याधारेण निर्दिष्टं वर्तते। ततः के प्रश्नाः सम्भविष्यन्ति परीक्षायां तेषां प्रश्नानाम् अत्र समुपस्थापनं कृतं वर्तते। एते प्रश्नाः परीक्षायै उपयोगिनः सन्ति। भवन्तः किञ्चित् ससावधानं पश्यन्तु। एसेस्वी पाठ्यक्रमस्य आधारेणैव प्रश्नाः वर्तन्ते। यथा प्रश्नपत्रं परीक्षायाम् आगच्छति तदनुसारम् अत्रैव प्रश्नाः सन्ति। अतः किञ्चित् सावधानतया वयम् अवलोकयामः। तत्र प्रथमः प्रश्नः अस्ति, कृताकृतप्रसङ्गो यो विधिः सः। कृत पुनः अकृत उभयोः प्रसङ्गः यत्र वर्तते, कृताकृतप्रसङ्गो य विधिः भवति सः किम् उच्यते? कः सः इति उच्यते? सः भवति नित्यः। तर्हि एतस्य उत्तरं भवति नित्य। तदनन्तरं प्रश्नः अस्ति, ग्रामणी प्लस् औ हियर् ह्रस्वो नपुंसके प्रातिपदिकस्य इज मोर फोर्सफुल दान इकोचि विभक्तौ ड्यू टू। तत्र एका परिभाषा अस्ति खलु, परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः। ततः एव प्रश्नः एकः आगच्छति, अवश्यम् एकः प्रश्नः। तर्हि अत्र इन् केस् ग्रामणी प्लस् औ अत्र ह्रस्वनपुंसके प्रातिपदिकस्य इति सूत्रं किमर्थं बलवत् भवति? कस्मात्? इकोचि विभक्तौ इत्यस्मात्। तर्हि इकोचि विभक्तौ अत्र विभक्तिसापेक्षत्वम् अस्ति। अतः विभक्तिसापेक्षत्वं भवति चेत् बहिरङ्गः भवति। पुनः अत्र किमुच्यते? ह्रस्वनपुंसके प्रातिपदिकस्य इत्यत्र विभक्तेः निरपेक्षता अस्ति। अतः विभक्तिनिरपेक्षत्वं भवति चेत् अन्तरङ्गत्वं भवति। तर्हि अत्र अन्तरङ्गत्वात् बलीयं भवति ह्रस्वनपुंसके प्रातिपदिकस्य। तर्हि कस्मात् भवति? अन्तरङ्गत्वात्। इत्युक्ते एतत् सूत्रं बलवत् भवति। किमर्थम्? अन्तरङ्गत्वात्। कित् आगमः कुत्र भवति? आदौ, अन्त्ये, अन्त्यात् अचः परं, सर्वस्य स्थाने। तर्हि कित् इति आगमः आद्यन्तौ टकितौ इति सूत्रेण निर्दिष्टः वर्तते। कित् आगमः अन्त्ये भवति। तदनु प्रश्नः अस्ति, निरवकाशो विधिः इज। निरवकाशविधिः कः? निरवकाशविधिः अन्तरङ्गत्वम्, अपवादत्वं, बहिरङ्गत्वं, नित्यत्वं। तर्हि निरवकाशविधिः भवति अपवादत्वं। तर्हि एतस्य उत्तरं भवति अपवादत्वम्। तदनन्तरं प्रश्नः अस्ति, ङिच्च इज मोर फोर्सफुल दान् अनेकाल् सित् सर्वस्य। इत्युक्ते प्रश्नः कः? ङिच्च इति सूत्रं बलवत् भवति कस्य अपेक्षया? अनेकाल् सित् सर्वस्य अपेक्षया। किमर्थं भवति? वस्तुतः ङिच्च इति सूत्रं पूर्वसूत्रम्, अनेकाल् सित् सर्वस्य परसूत्रं। पूर्व अपेक्षया परस्य बलवत्ता भवति, परन्तु अत्र अनेकाल् सित् सर्वस्य इति सूत्रस्य अपवादसूत्रं भवति ङिच्च। तर्हि परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषया ज्ञातं यत् परसूत्र अपेक्षया बलवत् कुत्र अस्ति? अपवाद। तर्हि अनेकाल् सित् सर्वस्य परसूत्रं भवति चेत् अपि ङिच्च सूत्रं बलवत् भवति। किमर्थं बलवत् भवति? वस्तुतः ङिच्च सूत्रम् अपवादसूत्रमस्ति, अतः अपवादत्वात् बलवत् भवति। In case of daitya plus ari, here akah savarne दीर्घः is more forceful than आद्गुणः due to। पश्यतु, एतादृशः प्रश्नः अवश्यम् एकः आगच्छति। अकः सवर्णे दीर्घ, अत्र दैत्य प्लस् अरि, अत्र उभयोः प्राप्तिः भवति। आद्गुणः अपि भवति, अकः सवर्णे दीर्घ उभयोः प्राप्तिः भवति। परन्तु एतत् सूत्रं बलवत् भवति, फोर्स्फुल् भवति। किमर्थं? वस्तुतः अकः सवर्णे दीर्घः इति सूत्रम् अपवादसूत्रमस्ति। तर्हि अपवादत्वात्। तदनन्तरं प्रश्नः अस्ति, अनियमे नियमकारिणी इज। तत्र सूत्रस्य षड्विधत्वं वर्तते खलु, संज्ञा च, परिभाषा च, विधिर्नियम एव च, अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणं। तर्हि तत्र परिभाषासूत्रस्य परिभाषा वर्तते। परिभाषासूत्रस्य लक्षणम् अस्ति अनियमे नियमकारिणी परिभाषा डिफिनेशन्। तर्हि अनियमे नियमकारिणी भवति परिभाषा। हुज् गुणवृद्धि विधीयते। कस्य गुणवृद्धि भवति?
आरम्भे एव सूत्रे एव प्रदत्तं वर्तते इको गुणवृद्धि। तर्हि इकः व्याकरणे इक् इक् कथनेन ऐ उण् इत्यस्य ईकारात् आरभ्य ऋल् ऋक् इत्यस्य ककारपर्यन्तं। तर्हि इक् इत्यत्र केषां ग्रहणं भवति? इ उ ऋ पुनः लृ एतेषां गुणः भवति। गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धि विधीयते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अर्थात् इकः एव इक् इति एतस्य इ उ ऋ लृ एतेषां गुणविधानं भवति। तदनन्तरं प्रश्नः अस्ति, टित् आगमः इस् यूज्ड्। टित् आगमः कुत्र भवति? आदौ, अन्त्ये, अन्त्यात् अचः परं, सर्वस्य स्थाने। तर्हि टित् कुत्र भवति? कित् भवति अन्ते, परन्तु टित् कुत्र भवति? टित् भवति आदौ। तर्हि एतस्य उत्तरं भवति आदौ। टित् आगमः आदौ भवति, निमित्तस्य आदौ। विभक्तिनिरपेक्षत्वं किं? विभक्तिनिरपेक्षता यत्र वर्तते तत् किमुच्यते? विभक्तिनिरपेक्षत्वम् इज अंतरंगत्वं। दधि प्लस अत्र, अत्र यणादेशे आन्तर्यं भवति। दधि पुनः अत्र इत्यत्र यण् आदेशः भवति खलु, दध्यत्र इति भवति। ई स्थाने य भवति। किमर्थं? परे अच् अस्ति, तर्हि इको यणच् इत्यनेन यण् आदेशः भवति, परन्तु ईकारस्थाने यकार आदेशः भवति। अत्र कीदृशम् आन्तर्यम् अस्ति? तर्हि आन्तर्यम् अत्र भवति स्थानकृतम् आन्तर्यम्। तदनन्तरं प्रश्नः अस्ति, ह्रस्वदीर्घप्लुताः स्युः। ह्रस्वदीर्घप्लुताः कुत्र भवन्ति? व्याकरणशास्त्रे ह्रस्वदीर्घप्लुताः कुत्र भवन्ति? अचः, इकः, हलः, अलः। तर्हि अचः एव ह्रस्वदीर्घप्लुताः भवन्ति, अचश्च इति सूत्रेण निर्दिष्टम्। वाग् प्लस हरिः इत्यत्र हकारस्थाने घकार आदेशः भवति। वाग् प्लस हरि, अत्र ह इति स्थाने झयोः अन्यतरस्याम् इति सूत्रेण ह स्थाने घ इति आदेशः भवति। वस्तुतः अत्र घकार आदेशः बाह्यप्रयत्न आधारेण भवति। यतोहि एतस्य बाह्यप्रयत्नः पुनः घ इत्यस्य बाह्यप्रयत्नः समानः भवति, तर्हि हकारस्थाने घकार आदेशः भवति। तर्हि अत्र कीदृशम् आन्तर्यम् अस्ति इति पृच्छति प्रश्नः। तर्हि बाह्यप्रयत्न आधारेण यत्र आदेशः भवति, बाह्यप्रयत्नः गुणः इति कथ्यते। तर्हि बाह्यप्रयत्नाधारेण भवति आदेशः, तर्हि अत्र भवति गुणकृतम्। मित् आगमः कुत्र भवति इति प्रश्नः। मित् कुत्र विधीयते? अन्त्यात् अचः परः, मिदचो अन्त्यात् परः इति सूत्रेण ज्ञापितं। मित् आगमः अन्त्यात् अचः परः भवति। टित्कितोः स्थानं निर्दिशति किं सूत्रं? टित्कितोः स्थाननिर्देशः आद्यन्त उटकितौ इति सूत्रेण भवति। इन अचश्च सूत्र अचः इज, अचः इति सूत्रं वर्तते। अचश्च इति सूत्रे अचः इति पदं कस्यां विभक्तौ अस्ति? कीदृशं पदमस्ति? प्रथमान्तं, द्वितीयान्तं, पञ्चम्यन्तं, षष्ठ्यन्तं। बहवः छात्राः प्रथमान्तम् इति वदन्ति यथा बालकः शब्दः, परन्तु अशुद्धम्। अत्र विभक्तिः वर्तते षष्ठी, तर्हि षष्ठ्यन्तम् इति साधु। मितः स्थानं निर्दिशति। मित् इत्यस्य स्थाननिर्देशः केन सूत्रेण भवति? तर्हि मिदचोऽन्त्यात् परः इति सूत्रेण ज्ञाप्यते। मित् आगमः अन्त्यात् अचः परः भवति, तर्हि अत्र मितः स्थानं निर्दिशति मिदचोऽन्त्यात् परः। स्थाने योगा इज्, स्थाने योगा का भवति? स्थाने योगा भवति षष्ठी, अनिर्धारितसम्बन्धविशेषः षष्ठी, स्थाने योगा बुद्ध्या, तर्हि स्थाने योगा भवति षष्ठी। तृज्वत् कृष्टुः इत्यत्र कृष्टृग्रहणे आन्तर्यं। तत्र तृज्वत् कृष्टुः, कृष्टु इति स्थाने कृष्टृ इत्यस्य ग्रहणं यदि क्रियते अत्र आन्तर्यं किं भवति? वस्तुतः तृजन्तशब्दाः बहवः सन्ति, पितृ, मातृ, भ्रातृ, दातृ, कृष्टृ, परन्तु कृष्टु इति उकारान्तशब्दस्य स्थाने कृष्टृ इत्यस्य यदि ग्रहणं क्रियते, आदेशः क्रियते, तर्हि अत्र आन्तर्यं भवति। कीदृशम् आन्तर्यम्? अर्थकृतम् आन्तर्यम्, अर्थसाम्यता अस्ति, अतः अर्थकृतम् आन्तर्यं भवति। कर्तरि शप् इज नॉट मोर फोर्सफुल देन
वृद्धादिभ्यः स्नम्। प्रश्नः अस्ति कर्तरि सप् नाट् फोर्स्फुल् अर्थात बलवत् नास्ति। एतत् सूत्रं किमर्थं बलवत् न भवति? कस्य अपेक्षया? वृद्धादिभ्यः स्नम् इति अपेक्षया। तर्हि कर्तरि सप् अस्ति नित्यसूत्र, वृद्धादिभ्यः स्नम् भवति अपवादसूत्र। तर्हि यदि नित्यसूत्रं पश्यामः एतस्य अपेक्षया अपवादसूत्रं बलवत् भवति खलु, तर्हि वृद्धादिभ्यः स्नम् बलवत् अस्ति, परन्तु कर्तरि सप् किमर्थं बलवत् न भवति? किं कारणं? किमर्थं निर्बलं भवति, दुर्बलं किमर्थं भवति? तत्र कारणमस्ति नित्यता। तर्हि एतस्य उत्तरं भवति नित्यत्वात्। यदि प्रश्नः भविष्यति वृद्धादिभ्यः स्नम् किमर्थं बलवत्, तर्हि अपवादत्वात्। परन्तु अत्र प्रश्नः अस्ति कर्तरि सप् किमर्थं बलवत् नास्ति, तर्हि एतस्य उत्तरं भवति नित्यत्वात्। प्रसङ्गं नाम किं? किं नाम प्रसङ्गं? प्रसङ्गम् इत्यस्य अर्थः भवति स्थानं। मित्रवत् कः? मित्रवत् भवति आगमः। मित्रवत् भवति आगमः। टाइप्स ऑफ आन्तर्यं। टाइप्स ऑफ आन्तर्यम्। आन्तर्यं कतिविधम्? एकः प्रश्नः आगच्छति परीक्षायाम्, आन्तर्यं कतिविधं? स्थाने अन्तरतमः इत्यत्र आन्तर्यं कतिविधम् इति प्रश्नः आगच्छति। तर्हि आन्तर्यं भवति चतुर्विधं, हलन्त भवति चतुर्विधं भवति। शत्रुवत् किमुच्यते? शत्रुवत् इज्, शत्रुवत् भवति आदेशः। एतत् पूर्वम् आलोचितमस्ति। दिस् इज नाट् ए डिविजन ऑफ आन्तर्यम्। एतत् आन्तर्यस्य भेदः नास्ति इति पृच्छति। स्थानकृतम्, अर्थकृतं, प्रमाणकृतं, प्रमेयकृतं। तर्हि एतत् आन्तर्यं न भवति। तर्हि एतस्य उत्तरं भवति प्रमेयकृतं। गुणकृतम् अत्र नास्ति। तर्हि प्रमेयकृतम् आन्तर्यस्य भेदः नास्ति। यत्र अनेकविधम् आन्तर्यं तत्र किम् आन्तर्यं बलीयं भवति। अत्र बलीयं भवति। वस्तुतः यत्र अनेकविधम् आन्तर्यं तत्र कीदृशम् आन्तर्यं बलीयः भवति? तत्र स्थानकृतम् आन्तर्यं बलीयः भवति। सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य बोध्यं। कुत्र बोध्यं? सप्तमी निर्देशन कार्यं यदि भवति तर्हि वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यं भवति। षष्ठी निर्दिष्टः आदेशः कस्य स्थाने भवति? तदर्थं परिभाषासूत्रम् अस्ति अलो अन्त्यस्य। तर्हि षष्ठी निर्दिष्टस्य आदेशः कुत्र भवति? अन्तस्य अले, अन्त्यस्य अलः स्थाने भवति। अलो अन्त्यस्य इति सूत्रेण ज्ञापितम्। अन्त्य अलः भवति चेत् अन्त्य अल् वर्णस्य स्थाने एव षष्ठी निर्देशेन आदेशः भवति। पंचमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य बोध्यं। पंचमी द्वारा यदि निर्देशः भवति, पश्यतु अत्र सप्तमी निर्देशः भवति तस्मिन्निति निर्दिष्टे पूर्वस्य सूत्रेण। पंचमी निर्देशेन यदि कार्यं भवति तर्हि अव्यवहितस्य कुत्र बोध्यं भवति? परस्य बोध्यं। तर्हि पंचम्यन्तपदं पूर्वं भवति, कार्यं भवति परे। तर्हि तस्मात् इति उत्तरस्य इति उच्यते, परस्य कार्यं भवति। अष्टाभ्यः औस् इति अत्र कया परिभाषया औषः सर्वस्य स्थाने भवति? औषः आदेशः सर्वस्य स्थाने भवति। किमर्थं? तर्हि तत्र परिभाषासूत्रम् अस्ति अनेकाल् सित् सर्वस्य। अनेन एव सूत्रेण ज्ञाप्यते। अनेकाल् भवतु, अनेक अल् विशिष्ट भवतु आदेशः। एक अल् नास्ति चेत् अनेकाल्, न एकाल् अनेकाल्। पुनः यदि सित् भवति, शकारः यदि इत् भवति, शकार इति भवति चेत् सः भवति सित्। सित् पुनः अनेकाल् सर्वस्य स्थाने भवति। तदर्थं सूत्रमस्ति अनेकाल् सित् सर्वस्य। अकृतविवाहः के? अकृतविवाहः के भवन्ति? पाणिनीयाः। तदनु प्रश्नः अस्ति स्वरितेन कः अभिधीयते? स्वरितेन कस्य बोधः भवति? नियमः, अतिदेशः, विधिः, अधिकारः। किं सूत्रं? यथा उच्यते धातोः, तर्हि धातोः इत्यत्र स्वरितचिह्नः अस्ति। स्वरितचिह्नः भवति चेत् सूत्रे तर्हि कीदृशं सूत्रमिति ज्ञाप्यते? अधिकारसूत्रः। तर्हि स्वरितेन अधिकारः भवति। नित्यात् बलीयः नास्ति, नित्यसूत्रात् बलीयः न भवति। एतस्य उत्तरं भवति परसूत्रं। पर अपेक्षया नित्यबलवान् भवति, परन्तु नित्यात् बलीयः न भवति परसूत्रं। तदनन्तरम् अस्ति प्रश्नः
परात् बलीयः अस्ति। पश्यतु, पर अपेक्षया परसूत्र अपेक्षया अन्तरङ्गसूत्रं बलीयं भवति, अपवादबलीयं भवति, नित्य अपि बलं भवति। अतः उपरोक्त सर्वम् इति उत्तरं साधु। बहिरङ्गं कुत्र असिद्धं भवति? बहिरङ्गम् असिद्धं कुत्र भवति? तर्हि अत्र एतस्य उत्तरं भवति अन्तरङ्गे। असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषया ज्ञायते। अनेकाल् आदेशः कस्य स्थाने भवति? एषः प्रश्नः पूर्वमेव आगतः। तर्हि अनेकाल् आदेशः कुत्र भवति? सर्वस्य स्थाने भवति। ची प्लस अनियर् सार्वधातुक अर्धधातुकयोः इति सूत्रेण कस्य गुणः विधीयते? पश्यतु, गुणः कस्य भवति? पूर्वमेव इको गुणवृद्धिसूत्रेण ज्ञापितं। तर्हि गुणविधानं कस्य भवति? इकः। तर्हि इक् इत्यस्य गुणविधानं भवति। अत्र इक् कुत्र अस्ति? ची इति पदे प्रकृतौ च प्लस इ अस्ति खलु। तर्हि अत्र ईकारस्य गुणः भवति चे भवति। चे प्लस अनीय चयनीय इति भवति। दिस् इज नॉट ए परिभाषा सूत्र। एतत् परिभाषा सूत्रं नास्ति। स्थाने अन्तरतमः, षष्ठीस्थाने योगः, अचश्च अदर्शनं लोपः। तर्हि एतत् सूत्रं परिभाषा सूत्रं न भवति। एतत् तु संज्ञासूत्रमस्ति, लोपसंज्ञाविधायकसूत्रम्। दिस् इज नॉट ए आगम। एषः आगमः नास्ति इति पृच्छति। कः आगमः न वर्तते? कुक् टुक् औस् नुम्। तर्हि एतस्य उत्तरं भवति औस्। औस् इति आदेशः भवति। दिस् सूत्र इज मोर फोर्सफुल देन ऑल सूत्र। किं सूत्रं? प्रत्येकं सूत्रापेक्षया बलवत् भवति। तर्हि एतत् सूत्रं भवति अपवादसूत्रं। तत्र पूर्वपर नित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति अत्र ज्ञापितम्। अपवादसूत्रं सर्वेभ्यः सूत्रेभ्यः बलवत् भवति। तर्हि अपवादसूत्रं मोर फोर्सफुल देन ऑल सूत्र। एवं प्रकारेण एते प्रश्नाः परीक्षायै उपयोगिनः आसन्। भवतां परीक्षायाः कृते अवश्यम् उपयोगिनः वर्तन्ते। भवन्तः अवश्यं प्रश्नान् लिखन्तु। यदि आवश्यकं तर्हि एतत् डौन्लोड् कृत्वा भवन्तः समीपे स्थापयन्तु। भवताम् अग्रे अपि सिद्धतायै हितकरः भवति। भवन्तः यदि इच्छन्ति तर्हि एतत् अन्येभ्यः परीक्षार्थिभ्यः अपि प्रेषयन्तु, येन सर्वेपि उपकृताः भविष्यन्ति। भवतां सर्वेषां कृते मदीयाः शुभकामनाः वर्तन्ते। भवन्तः जीवने सफलाः भवन्तु। संस्कृतमातुः सेवायां संलग्नाः भवन्तु। अस्तु, पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।